अथ पञ्चमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेया एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवान उवाच संन्यासा कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसंन्यासात् कर्मयोग विशिष्यते ज्ञेयसा नित्यसंन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाभावो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितसम्यग् उभयोर्विन्दते फलम्। यस्य यत्साङ्ख्यैर्प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यञ्च योगञ्च यः पश्यति स पश्यति। संन्यासस्तु महाभावो दुःखमाप्तो मयोगतः योगयुक्तो मनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो शुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलमन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते स न पापेनां पद्मपत्रमिवाम्बसा कायेना मनसा बुद्ध्या केवलै इन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्यक्त्मात्मशुद्धये। युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तकामकारेण फलेसक्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैवासुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तत्तज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवजज्ञानं प्रकाशयति तत्परं तद्बुद्धया तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्दोषकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गणिगविहस्तिनि शुनि चैवाश्वपाके च पण्डिता समदर्शिनः इहैवा तैरिता सर्गाः येषां स्याम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्ररुष्येत् प्रियं प्राप्यः नो द्विजयेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते। ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तकौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात्। कामक्रोधोद्भवं वेगं सयुक्ता ससुखी नरः योऽन्ता सुखोऽन्तरा रामः सतान्तर्ज्योतिरेव यः सयोगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं। ऋषयाक्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूत इति रताः कामक्रोधवियुक्तानां यतिनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां। स्पर्शान् कृत्वा बहिर्वायान् चक्षुश्चैवान्तरे ब्रुवोः प्राणपाणौ समुकृत्वा नासाभ्यान्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः। विगते चाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति।